सदा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द दशकं 75 कंसवदम् प्रातः सन्त्रस्त भोजक्षितिपतिवचसा प्रस्तुते मल्लधूर्ये संगे राज्ञां च मञ्चानभिययुषिकते नन्दगोपेऽपि हर्म्यं कंसे सौधातिरूढे त्वमपि सकफलः सानुगश्चारुवेषो रङ्गद्वारं गतो भूः कुपित कुवलयापीठ नागावलीटं प्रातः सन्द्रस्तभोजक्षितिपतिवचसा प्रस्तुते मल्लधूर्ये संगे राज्ञां च मञ्चानभिययुषिघते नन्दगोपेऽपि हर्म्यं कंसे सौधातिरूढे त्वमपि सकफलः सानुगश्चारुवेषो रङ्गद्वारं गतो भूः कुपितकुवलयापीठ नागावलीटं पाबिष्टाभेः मार्गात् धृतमिति वचसा निष्ठुरगृद्धबुद्धेः अम्बष्टस्य प्रणोधा तदिगजवजुषा हस्तिना गृह्यमाणः केलीमुक्तोत गोपीकुचकलश चिरः पर्थिनं कुम्भमस्य व्याहत्य लीयदास्त्वं चरणभुवि पुनः निर्गतो वल्गुहासी पापिष्टाभेहि मार्गात्कृतमिति वचसा निष्ठुरगृद्धबुद्धेः अम्बष्टस्य प्रणोधा धतिगजवजुषा हस्तिना गृह्यमाणः केलीमुक्तोत गोपीकुचकलशचिरः पर्थिनं कुम्भमस्य व्याहत्य लीयदास्त्वं चरणभुवि पुनः निर्गतो वल्गुहासी हस्तप्राभ्योभ्य गम्यो जटिति मुनिजन सेवधावन् गजेन्द्रं क्रीडन्नाभत्य भूमौ पुनरपि पततस्तस्य दन्तं सजीवं मूलादुन्मूल्य तन्मूलकम् अहितमहा मौक्तिकान् यात्ममित्रे प्राधास्त्वं हारमेभिः
हारमेभिः ललितविरचितं ललितविरचितं राधिकायै दिशेति राधिकायै दिशेति हस्तप्राभ्योऽभ्यगम्यो झटिति मुनिजन सेवधावन् गजेन्द्रं ग्रीढन्नाभत्य भूमौ पुनरपि पततस्तस्य दन्तं सजीवं मूलादुन्मूल्य तन्मूलकमहितमहा मौक्तिकान् यात्ममित्रे मूलादुन्मूल्य तन्मूलकमहितमहा मौक्तिकान् यात्ममित्रे प्रादास्त्वं हारमेभिः ललितविरचितं राधिकायै दिशेति गृह्णानं तन्दमंसे गृह्णानं तन्दमंसे युतमतहलिना युतमतहलिना रङ्गमङ्गाविशन्तं रङ्गमङ्गाविशन्तं त्वामङ्गल्याङ्ग त्वामङ्गल्याङ्ग भङ्गीरभ भङ्गीरभ सकृतमनो सकृतमनो लोचना वीक्ष्य लोकाः लोचना वीक्ष्य लोकाः हंहो धन्योनु हंहो धन्योनु नन्दो नहि नहि नन्दो नहि नहि पशुपालाङ्गना पशुपालाङ्गना नो यशोधा नो यशोधा नो नो धन्येक्षणाः नो नो धन्येक्षणाः स्मस्त्रिजगति स्मस्त्रिजगति वयमेवेति वयमेवेति सर्वे ससंशुः सर्वे ससंशुः गृह्णानं तन्दमं ते युतमतहलिना रङ्गमङ्गाविशन्तं त्वामङ्गल्याङ्गभङ्गीरभसकृतमनो लोचना वीक्ष्य लोकाः हंहो धन्योऽनुधन्दो नहि नहि पशुपालाङ्गना नो यशोदा नो नो धन्येक्षणा संसृजगति वयमेवेति सर्वे ससंशुः पूर्णं ब्रह्मैव साक्षात् साक्षात् निरवति निरवति परमानन्त परमानन्त सान्द्रप्रकाशं सान्द्रप्रकाशं गोपेषु त्वं गोभेषु त्वं व्यलाशी व्यलाशीर्न खलु बहुजनैः न खलु बहुजनैः तावथा वेतितो भूः तावथा वेतितो भूः दृष्ट्वा धत्वां तथेथं तथेथं प्रथममुभगते प्रथममुभगते पुण्यकाले जनौकाः पुण्यकाले जनौकाः पूर्णानन्दा पूर्णानन्दा विपाभाः विपाभाः सरसमभिजगुः सरसमभिजगुः त्वत्कृतानि स्मृतानि त्वत्कृतानि स्मृतानि पूर्णं ब्रह्मैव साक्षात् निरवति परमानन्द सान्द्रप्रकाशं गोपेषु त्वं व्यलाशीर्न खलु बहुजनैः तावथा वेतितो भूः दृष्ट्वा धत्वां तथेथं प्रथममुभगते पुण्यकाले जनौकाः पूर्णानन्दा विपापाः सरसमभिजगुः त्वत्कृतानि स्मृतानि चाणूरो मल्लवीरः
चाणूरो मल्लवीरः तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाबिपेते झटिति मिथो मुष्टिपादाधिरूक्षम् उत्पादापाद नाकर्षण विवितरणान् यासतां तत्र चित्रं मृद्यो प्रागेव मल्ल प्रभुरघमतयं भूरिशो बन्धमोक्षान् चाणूरो मल्लवीरः तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाबिपेते झटिति मिथो मुष्टिपादाधिरूक्षम् उत्पादाभादनाकर्षण विवितरणान् यासतां तत्र चित्रं मृद्यो प्रागेव मल्ल प्रभुरगमतयं पूरिशो बन्धमोक्षान् हादिक्कष्टं कुमारौ सललितवपुषौ मल्लवीरौ कठोरौ नत्रक्ष्यामो व्रजामः त्वरितमिति जने भाषमाने तदानीं चाणूरं तं करोत् ब्राह्मण विकलतसुं बोधया मासिधोर्व्यां पिष्टो भून् मुष्टिगोभी धृतमतहलिना नष्टशिष्टैर्दधावे हादिक्कष्टं कुमारौ सललितवपुषौ मल्लवीरौ कठोरौ नत्रक्ष्यामो व्रजामः त्वरितमिति जने भाषमाने तदानीं चाणूरं तं करोत् ब्राह्मणविकलतसुं बोधयामासिधोर्व्यां बिष्टो मुष्टिकोऽपि धृतमतहलिना नष्टशिष्टैर्दधावे कंसः संवार्य धूर्यं कलमतिरवितन् कार्यमार्यान् पितॄंस्तान् आहन्तुं व्याप्तमूर्तेः तव च समसिषत् दूरमुत्सारणाय रुष्टो दुष्टोक्तिभिः दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्जमञ्जन्नुतञ्जत् गड्गव्यावल्गदुःसङ्ग्रहमपि च हठात् गड्गव्यावल्गदुःसङ्ग्रहमपि
दुःसङ्ग्रहमपि च घटात् प्राग्रहीरौग्रसेनीं कंसः संवार्य धूर्यं कलमतिरविधन् कार्यमार्यान् पितॄंस्तान् आगन्तुं व्याप्तमूर्तेः तव च समसिषत् दूरमुत्सारणाय रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्जन्नुतञ्जत् गड्गभ्यावल्गदुःसङ्ग्रहमपि च हडात् प्राग्रहीरौग्रसेनीं सत्यो सत्यो निष्पिष्टसन्धिं भुवि नरपतिम् आभात्य दस्योपरिष्टात् त्वय्याभात्ये तथैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः किं प्रूमस्तथानीं सततमभिभिया त्वत्कदात्मा सबेजे सायुज्यं त्वद्वधोत्था परमपरमियं वासना कालनेमेः सद्यो निष्पिष्टसन्धिं भुवि नरपतिमाभात्य दस्योपरिष्टात् त्वय्याभात्ये तथैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः किं प्रूमस्तथानीं सततमपिभिया त्वद्गदात्मा सबेजे सायुज्यं त्वद्वधोत्था परमपरमियं वासना कालनेमेः तत्प्रातॄनष्टभिष्ट्वा त्रिधमतपितरौ सन्नमन् उग्रसेनं कृत्वा राजानमुच्चैः यदुकुलमखिलं मोदयन् कामदानैः भक्तानाम् उत्तमञ्चोत्वम् अमरगुरो आब्दनीतिं सकायं लब्ध्वा दुष्टो नगर्यां पवनपुरपते रुन्धि मे सर्वरोगान् तत्प्रातॄनष्टभिष्ट्वा त्रिधमतपितरौ सन्नमन् उग्रसेनं कृत्वा राजानमुच्चैः यदुकुलमखिलं मोदयन् कामदानैः भक्तानामुत्तमञ्चोत्वम् अमरगुरोः आब्दनीतं सकायं लब्ध्वा दुष्टो नगर्यां पवनपुरपते रुन्धि मे सर्वलोकान् श्रीहरये नमः।